मेधां देवगणाः पितरश्चोपासते तया माम् अद्य मेधयाग्ने मेधाविनं कुरु। गुरु ब्रह्मा गुरु विष्णु गुरुरेव महेश्वरः गुरुः साक्षात् परं ब्रह्म तस्मै श्री गुरवे नमः। लीलाचल निवासाय नित्याय परमात्मने कृष्णभद्राभ्यां जगन्नाथाय ते नमः। सदाशिव समारंभां शंकराचार्य मध्यमाम् अस्मदाचार्य पर्यन्तां वन्दे गुरु परम्पराम्। परम सम्माननीयाः व्यासश्री परिवारस्य महामान्याः सदस्याः संस्कृत मातुः सेवया दत्तप्राणाः भारतस्य लब्धप्रतिष्ठ विश्वविद्यालयेषु समागताः संयोजिताः अत्र व्यासश्री ज्ञानदीपपटले विद्वांसः भारतात् बहिरपि आगताः विद्वांसः परम हर्षस्य अयं विषयः यत् व्यासश्री ज्ञानदीप ज्ञानयात्रायाः अव्याहता गतिः सर्वत्रैव भूमण्डले इदानीं ख्याता अस्ति। अस्मिन् क्रमे प्रायशः 300 व्याख्यानानाम् आयोजनं सामूहिकतया अविच्छिन्न धारया एव केवलमेव व्यासश्री ज्ञानदीप संस्थापकतः कृता। एतत् केवलं भगवत्याः शारदाम्बिकायाः आशीर्वादः अपि च तलस्पर्शी विदुषाम् उत्साहः। अस्मिन् क्रमे अद्य अस्माभिः प्रार्थिताः जगद्गुरु श्री रामानंद राजस्थान संस्कृत विश्वविद्यालयस्य दर्शनशास्त्रस्य महन्तः विद्वांसः दर्शनशास्त्रे कृतप्रयासाः येषां दर्शनालोकेन जगत् आलोकिता तादृशः विद्वांसः शास्त्री कौशलेन्द्र दास महोदयः। अस्माकं प्रार्थनाम् अंगीकृत्य इमे विद्वांसः अद्य संयुक्ताः सन्ति। तत्र तु विषयः अपि तैः चितः यत् रामानन्द दर्शनस्य अपूर्वता अपूर्वं यद् वस्तु प्रथयति विना कारणकलां जगद्ग्रावपक्षम् अस्माकम् अभिनव गुप्तस्य उक्तिरियम्। अतएव या अपूर्वता विद्यते ताम् अपूर्वताम् उपस्थापयितुं दर्शन श्रृंखलायाम् इमे आचार्याः समागताः सन्ति। अद्य तु संयोजकत्वेन अस्माकं प्रिय भ्रातरः झारखण्डतः एव गतिकृष्ण पाणिग्राही महोदयः संयुक्ताः भविष्यन्ति। सर्वेषां काव्यिक अभिवादनं स्वागतार्थम् अस्माभिः संयुक्ताः सन्ति प्रोफेसर प्रमोद चंद्र मिश्र महोदयः श्री जगन्नाथ संस्कृत विश्वविद्यालयस्य। अपि च वैदिक मंगलेन कार्यक्रममिमं निर्विघ्नं परिसमापयितुं शृंगेरी प्रदेशात् एव समागताः सन्ति दुर्गाशरण रथ महोदयः। आचार्य हरे कृष्ण सरस्वती महोदयः अस्माभिः इदानीं सम्प्रार्थिता ते अपि आगमिष्यन्ति। अपि च सर्वेषां धन्यवादार्थं समागताः सन्ति आचार्याः उमाकान्त पण्डा महोदयः अस्माकं निर्देशकः। महर्षि व्यासदेव राष्ट्रीय प्राच्य विद्या गवेषणा केन्द्रस्य इयमेव भवति ज्ञानयात्रा। आगच्छन्तु इदानीं काल विलम्बं न कृत्वा एव वयं तावत् दर्शन तत्त्वं श्रोष्यामः। तत्र आदौ अस्माकं या परम्परा वर्तते तां परम्परां मुररीकृत्य वैदिक मंगलाचरणार्थम् अहं तावत् दुर्गाशरण रथ महोदयम् अनुरुन्धे। दुर्गाशरण रथ महोदय इदानीं वैदिक मंगलवाक्यम् उपस्थापयिष्यन्ति ततः गतिकृष्ण महोदय कार्यक्रमं प्रसारयिष्यन्ति। श्री गुरुभ्यो नमः। हरिः ओम। चक्षुषः पितामनसा हि धीरो घृतमेने अजनन्नं नामाने यदेदन्ता अथिवे अप्रथेता विश्वकर्मा विमना आद्विहाय धाता विधाता परमोता संदृक् तेषामिष्टानि शमिषामदन्ति यत्र सप्तर्षेन् पर एकामाहुः यो नः पिता जनिता यो विधाता धामानि वेद भुवनानि विश्वा यो
देवानान्नामधा एक एव तज्ञो सम्प्रश्नं भुवनायन्त्यन्या विश्वकर्मा ह्यजानष्टदेव आदद्गन्धर्वो अभवद्वितीया पिता जनितौषधीनामपां गर्भं व्यददात् पुरुत्राओ अस्तु गतिकृष्ण महोदय कार्यक्रम अग्रेसारयतु। नीलांचल निवासाय नित्याय परमात्मने बलभद्र सुभद्राभ्यां जगन्नाथाय ते नमः। नमः सभाभ्यः सभापतिभ्यश्च। व्यासस्त्री परिवारस्य ज्ञानदीप शतव्याख्यानमालायाः तृतीय भागे उपस्थितेभ्यः सर्वेभ्यः मत्पक्षतः अस्माकं व्याख्यानमाला पक्षतः धन्यवादः अभिनन्दनः। अधुना अस्माकं समीपे उपस्थिताः ये सदस्यगणाः सन्ति तेषां परिचयः अग्रजकल्पः भ्राता बुद्धेश्वर षडङ्गी महोदयेन प्रदत्तवन्तः। महामहनीय मेधाविन् त्वदीयं स्वागतं कुर्मः त्वदीयं स्वागतं कुर्मः। गुरोर्गीर्वाणवाणाय त्वदीयं स्वागतं कुर्मः त्वदीयं स्वागतं कुर्मः। दिनो नो धन्यतममेतत् इयं मङ्गलमयी वेला। वयं ज्ञानिनः एते त्वदीयं स्वागतं कुर्मः त्वदीयं स्वागतं कुर्मः। न काचित् भावना भक्ति न काचित् साधना शक्ति परम श्रद्धा सुमंजलिभिः त्वदीयं स्वागतं कुर्मः त्वदीयं स्वागतं कुर्मः। स्वागतकरणाय अहम् अधुना अनुरोधं करोमि प्रोफेसर प्रमोद चंद्र मिश्र महोदयान् जः श्री जगन्नाथ संस्कृत विश्वविद्यालय साहित्य विभागे पूर्व प्राचार्यः आसीत् पुरीतः महोदय स्व कविता माध्यमेन स्वागत आदि कुर्वन्तु। मान्यवरः प्रमोद चंद्र मिश्र महोदयः चतुर्मुख मुखं भोज वनहंस वधुर्मम मानसे राजतं नित्यं सर्वशुक्ला सरस्वती। परमवन्दनीयाः व्यासश्री परिवारस्य अध्यक्षाः आचार्याः हरे कृष्ण शतपथि महाभागाः उपस्थिताः सर्वे विश्वविख्यातः विद्वांसः व्यासश्री परिवार सदस्याः। अस्माकं परमं सौभाग्यं
व्यासस्त्री नामकम् अनुष्ठानमिदं प्रति रविवासरम् अपूर्वं कार्यक्रमम् आयोजयति। अत्र पुनः अद्य अपूर्वता संयुक्ता अस्ति, अपूर्वेपि अपूर्वता अस्तु नाम। एवं भूतस्य कार्यक्रमस्य अध्यक्षवर्याणां कुलपति प्रवराणाम् आचार्य हरे कृष्ण सत्पथि महोदयानां आदौ कार्यक्रमस्य प्रारम्भे वयं स्वागतं कुर्मः। श्री हरे कृष्ण खाली बेटे बात गलानी YDD इति मध्ये जः आगतः कृपया म्यूट इति कुर्वन्तु। अध्यक्षाणां मतिमतां विश्वविख्यात धीमतां स्वच्छाहं स्वागतं कुर्वे श्रीहरे कृष्ण वाग्मिनाम्। अस्माकं अध्यक्षपादाः आचार्यः हरे कृष्ण सत्पथि महोदयाः विश्वविख्यातः वाग्मिनः, येषां कृते आभाणकं प्रसिद्धम् अस्ति हरे कृष्ण समो वाग्मी न भूतो न भविष्यति। एवं भूताः विद्वत्प्रवराः अस्माकं अध्यक्षपादाः तेषां कार्यक्रमस्य प्रारम्भे वयं स्वागतं व्याहरामः। अध्यक्षाणां मतिमतां विश्वविख्यात धीमतां स्वच्छाहं स्वागतं कुर्वे श्रीहरे कृष्ण वाग्मिनाम्। अस्मिन् अपूर्वे कार्यक्रमे अस्माकं ये आधार पुरुषाः सन्ति, अत्र व्यासश्री शतज्ञानदीप व्याख्यानमालायाः तृतीयं पुष्पं प्रस्फुटति। तत्र जे आधार पुरुषाः सन्ति जगद्गुरु रामानन्दाचार्य राजस्थान संस्कृत विश्वविद्यालयस्य दर्शन विभागस्य अध्यक्षः शास्त्री कौशलेन्द्र दास पादाः। पुनश्च वयं पश्यामः तेषां विषयः वर्तते श्री रामानंद दर्शनस्य अपूर्वता। एवं भूतः विषयः सर्वेषां विदुषां श्रुतिपथं आगमिष्यति। अपूर्वता प्रथिताया श्री रामानंद दर्शने सा न श्रुतिपथं सम्यक् आगमिष्यति साम्प्रतं। सम्प्रति सा वाणी अपूर्वता अस्माकं श्रुतिपथं आगमिष्यति। वयम् अस्मिन् क्षणे उपस्थितानां आधार पुरुषाणां शास्त्री कौशलेन्द्र दास पादानां स्वागतं कुर्मः। आधार पुरुषत्वेन प्रीत्या भीत्या विराजतां पद्य पुष्पोपहारेण स्वागतं क्रियते मया। अद्य तेषां आधार पुरुषाणां वयं स्वागतं कुर्मः। कथं स्वागतं करिष्यामः? वयं तु बहु दूरे भवामः, ते तु बहु दूरे सन्ति। अहं तु श्री जगन्नाथ धाम्नि पूज्यामस्मि, ते तु तत्र राजस्थाने सन्ति। अस्तु उपहारं प्रदाय। कीदृशम् उपहारं? तत् उपहारं भवन्तः द्रक्ष्यन्ति। पद्यपुष्पोपहारेण तेषां वयं स्वागतं कुर्मः। श्रीकौशलेन्द्र दासानां शास्त्री पूर्वं विराजतां सादरं स्वागतं कुर्वे विदुषां दिव्यचक्षुषाम्। एवं भूतानां विद्वत्प्रवराणां स्वागतं अस्माभिः कृतं। पुनश्च वयं पश्यामः अत्र अयं यः अपूर्वः कार्यक्रमः अस्माकं दृष्टिपथं श्रुतिपथं च युगपत् समायाति। तत्र कारणभूताः सन्ति अस्माकं समन्वयकवर्याः बुद्धेश्वर षडङ्गिनः। तेषाम् अपूर्वया चेष्टया एवं भूतः कार्यक्रमः पूर्णतां भजते। अतः तेषां वयं स्वागतं कुर्मः। समन्वयक विज्ञानां बुद्धेश्वर षडङ्गिनां सादरं स्वागतं कुर्वे
सभा शोभैकधीमताम् सभायाः शोभा कथं वर्धिष्यते तत्र केवलं धीः जेषां लसति एवं भूताः बुद्धेश्वर षडङ्गिनः समन्वयकवर्ज्याः तेषां वयं स्वागतं कुर्मः। अद्य संयोजकपदे सन्ति गतिकृष्ण महोदयाः तेषामपि स्वागतं कुर्मः। संयोजकपदे रम्ये राजतां शुद्धचेतसां सस्नेहं स्वागतं कुर्वे गतिकृष्णाख्यधीमताम्। पुनश्च वयं पश्यामः समग्र भारतवर्षस्य विद्वांसः भारतात् बहिरपि समग्र विश्वस्य संस्कृतप्रियाः विद्वांसः अत्र एकत्रिताः सन्ति। तेषामपि स्वागतं कुर्मः। देशस्य नो भारत संज्ञकस्य जे विज्ञवर्ज्या विलसन्ति धीराः सुस्वागतं स्वागतमत्र तेषां नानाकलाकौशलकोविदानां गवेषकाणाम् अध्यापकानां प्राध्यापकानां छात्राणां सर्वेषाम् उपस्थितानां विदुषां स्वागतं सुस्वागतं व्याहरामः। जयतु भारतं जयतु संस्कृतम्। सधन्यवादः महोदयाः। भवतः कविता माध्यमेन सर्वेषां विदुषाणां स्वागतकरणाय अतिरमणीयं मनोमुग्धकरं भवदीय स्वागत गीति। धन्यवाद। इदानीं साक्षात् महोदयाः कार्यक्रमम् अग्रे सारयिष्यन्ति। सत्पति महोदयाः इदानीं यावत् न संयुक्ताः तथापि आगमिष्यन्ति तेषां व्याख्यानं स्यात्। आं महोदय। दर्शयतीति दर्शनं जीवने दर्शनस्य अत्यावश्यकता भवति। न केवलं भारतवर्षे समग्र विश्वेऽपि दर्शनस्य महात्म्यम् अति विचित्रम् अति चित्रितम्। अतः अद्य अस्माकं दार्शनिक विषयवस्तु भवति श्रीरामानन्द दर्शनस्य अपूर्वता। अस्मिन् विषये अद्य स्ववक्तव्यं प्रदानं करिष्यन्ति महोदयाः दर्शन विभागस्य विभागमुख्यः डॉक्टर कौशलेन्द्र दास महोदयाः जः जगद्गुरु रामानन्दाचार्य संस्कृत विश्वविद्यालय राजस्थान जयपुरतः। अतः अहम् अनुरोधं करोमि महोदयं स्व अभिभाषणं प्रारम्भं कुर्वन्तु। नमो नमः। मैं एक निवेदन करना चाहता हूँ। आप कौन सा बोल रहे हैं? मैं प्रोफेसर राकेश गोस्वामी बोल रहा हूँ। प्रणाम सर, प्रणाम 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 जी। मैं यहाँ पर मौजूद सभी विद्वान जनों से एक अनुरोध करना चाहता हूँ जी कि मेरे जैसे कुछ ऐसे लोग भी जुड़े हैं जिनको संस्कृत का ज्ञान नहीं है, तो यदि सबको उचित लगे तो आप अपना भाषण हिंदी में करें तो हम जैसे लोगों को भी समझ में आएगा। ये मेरा अनुरोध है। नहीं, ये ठीक है राकेश जी, लेकिन ये तो हमारा सांस्कृतिक प्लेटफॉर्म है। हाँ, तो नहीं, पहले दोनों में बोलेंगे, दोनों में मिक्स कर देते हैं। इसीलिए ये संस्कृत प्लेटफॉर्म है ना, संस्कृत का भी तो मर्यादा रखना पड़ेगा। इसीलिए संस्कृत में बोलेंगे, उसमें हिंदी बोल सकते हैं, पूरा हिंदी में नहीं बोल पाएंगे। मैं निवेदन करता हूँ, आपका परिचय करवा दूं। आदरणीय राकेश गोस्वामी जी प्रोफेसर हैं इंडियन इंस्टीट्यूट ऑफ मास कम्युनिकेशन नई दिल्ली में, और आप बहुत अच्छा सर, मुझे बहुत अच्छा खुशी हुई, मैंने लिंक भेजा था, आप जुड़े। तो हम लोग संस्कृत हिंदी मिक्स करते हैं, इस बहाने आप थोड़ा संस्कृत का भी श्रवण करेंगे तो आनंद आएगा सर जी। अच्छा, कौशलेंद्र जी हाँ, खाली 1 मिनट, अभी सर आ गए हैं, सतपति जी से आशीर्वाद लेके हम लोग शुरू करते हैं। जी, आप पहले सर का एक बार स्वागत कर दें सर। तो इदानीम अस्माकं तु सभापतयः मान्याः हरिकृष्ण सतपति महोदय संयुक्ताः सन्ति। अहं सम्प्रार्थये आचार्याणाम् आशीर्वचनम् आदौ भवतु, तदनन्तरमेव अस्माकं कार्यक्रमः भविष्यति। आचार्य हरिकृष्ण सतपति महोदय।
अतः किम् अभवत्? सत्पति महोदय नागतः वा? अहम् उपस्थितः। नमस्काराः कुशलेन्द्र दास महोदयः भवतां स्वागतं सुस्वागतं। प्राप्यते नरः गुरुणाम् आशीर्वचन, अतः आशीर्वचनार्थ अहम् अनुरोधं करोमि। अधुना प्रोफेसर हरिकृष्ण सत्पति महोदयं प्रति आशीर्वचनस्य मम आशीर्वचनस्य कापि आवश्यकता नास्ति। स्वयम् अस्माकं रामानंद दर्शनस्य ये प्रवक्तारः सन्ति, विशिष्टाः विद्वांसः, कौशलेन्द्र दास स्वामिनः आशीर्वादः सर्वदा अस्माकं कृते आशीर्वादं कुर्वन्ति। तेषाम् आशीर्वादः अद्य काम्यः। अस्माकं परिवारपक्षतः एतादृशः यः कार्यक्रमः भवति, सः सर्वदा तादृशः कार्यक्रमः सर्वेषां श्लाघनीयः, प्रशंसनीयः एव भवति। अतः अद्य रामानंद दर्शनस्य अपूर्वता इति भारतीय दर्शन परंपरायाः एकस्य गुरुत्वपूर्णस्य अंशस्य प्रसंगे कौशलेन्द्र दास महोदयाः एव स्वकीयम् अभिभाषणम् उपस्थापयन्ति। तदर्थम् अस्माकं परिवारस्य बहवः ज्येष्ठाः, कनिष्ठाः, वरिष्ठाः सदस्याः एव उपस्थिताः सन्ति। बुद्धेश्वर षडङ्गी महोदयाः, अन्ये अपि ये अस्माकं सूत्रधार स्वरूपाः तेपि अत्र उपस्थिताः सन्ति। अतः प्रथमतः तेषाम् आशीर्वचनम् अस्तु, तेषां भाषणम् अस्तु। अनन्तरं वयं सर्वे पुनः आलोचनं करिष्यामः। समयस्य सदुपयोगः भवेत् इति मनसि निधाय बारंबारम् अस्माकं मुख्य आधारपुरुषेभ्यः, शास्त्री महोदयेभ्यः, कौशलेन्द्र दास महोदयेभ्यः स्वागतं सुस्वागतं विनिवेदयामि। तथा जे कनिष्ठाः, जे वरिष्ठाः विद्यन्ते सदस्याः विभिन्नेभ्यः प्रान्तेभ्यः आगत्य अत्र संयुक्ताः सन्ति, तेभ्यः सर्वेभ्यः एव अभिनन्दनानि विनिवेदयामि। कनिष्ठेभ्यः सर्वेभ्यः अनुसन्धातृभ्यः, विद्यार्थिभ्यः, विद्यार्थिनीभ्यः, सर्वाभ्यः विद्यार्थिनीभ्यः एव शुभकामनाः, शुभाशीर्वादं विनिवेद्य सम्प्रति कौशलेन्द्र दास महोदयानां कृते अस्माकं सामूहिक अनुरोधः ते रामानंद दर्शनस्य अपूर्वताम् इति विषयम् आधारीकृत्य स्वकीयम् ओजस्वी भाषणम् उपस्थापयन्तु। धन्यवादाः, नमस्कारः। श्रीमन्तं श्रुतिवेद्यमद्भुतगुणग्राम्याग्ररत्नाकरम्। मम ध्वनिः श्रूयते आचार्याः? श्रूयते। आं महोदय श्रूयते। आं श्रूयते। अग्रे सारयतु। प्रकाश महोदयानाम् अपि वाक्यं सम्मानं कृत्वा कदाचित् वदतु। यूट्यूब् मध्ये आगमिष्यति, तस्य हिन्दीतर्जनमपि करिष्यामः। किन्तु यतोहि संस्कृत प्लाट्फार्म् संस्कृतस्य भवति, एतदर्थं संस्कृतेन महती चर्चा अपेक्ष्यते। वैदेशिकाः ये सन्ति ते तु संस्कृतमेव अवगच्छन्ति, तत्रापि अस्तु। अग्रे सारयन्तु आचार्य। श्रीमन्तं श्रुतिवेद्यमद्भुतगुणग्राम्याग्ररत्नाकरम् प्रेयः स्वेक्षणसंसुलज्जितमही जाताक्षिकोणेक्षितम् भक्ताशेषमनोभिवाञ्छितचतुर्वर्गप्रदं स्वर्द्रुमम् रामं स्मेरमुखाम्बुजं शुचिमहानीलाश्मकान्तिं भजे। जयत्यतिबलो रामो लक्ष्मणश्च महाबलः राजा जयति सुग्रीवो राघवेणाभिपालितः। दासोऽहं कौसलेन्द्रस्य रामस्याक्लिष्टकर्मणः हनूमान् शत्रुसैन्यानां निहन्ता मारुतात्मजः। न रावणसहस्रं मे युद्धे प्रतिबलं भवेत् शिलाभिस्तु प्रहरतः पादपैश्च सहस्रशः। अर्दयित्वा पुरीं लङ्काम् अभिवाद्य च मैथिलीं समृद्धार्थो गमिष्यामि निशतां सर्वरक्षसाम्। सीतानाथ समारम्भां रामानन्दार्य मध्यमाम् अस्मदाचार्य पर्यन्तां
वंदे गुरु परंपराम, वंदे गुरु परंपराम, वंदे गुरु परंपराम। आनंद भाष्य करतारम, आनंद पथ दर्शकम, आनंद निलयम वंदे रामानंदम जगद्गुरुम, आनंद निलयम वंदे रामानंदम जगद्गुरुम। महर्षि व्यास देव राष्ट्रीय प्राच्य विद्या गवेषणा केंद्रेण राउरकेला नगरस्थितेन ओडिशा प्रान्तेन व्यासश्री शतज्ञानदीप व्याख्यानमालायाम् अद्य तृतीय पुष्पं समायोज्यते, यस्मिन् हि भारतीय ज्ञान परंपरा इत्यस्मिन् कार्यक्रमे अद्य जगद्गुरु भगवत्पादस्य श्रीमद् रामानन्दाचार्यस्य दर्शनस्य अपूर्वता इति विषये तत्र श्रीमदाचार्याणां सभापति महोदयानां आचार्य हरिकृष्ण शतपथि महोदयानां सानिध्ये महत् सानिध्ये एतेषां श्रीमदाचार्याणाम् एते हि कुलपतिचराः वर्तन्ते तिरुपतिस्थस्य राष्ट्रीय संस्कृत विश्वविद्यालयस्य भुवनेश्वरस्य किस् विश्वविद्यालयस्य एतेषां चरणारविन्देषु प्रणामान् विनिवेद्य अत्र विशिष्टाः काव्यशास्त्रविदः श्री जगन्नाथ संस्कृत विश्वविद्यालयस्य आचार्याः पूज्याः श्री प्रमोदचन्द्र मिश्र आचार्याः सन्ति। एतेषां चरणारविन्देषु अपि प्रणामाञ्जलिं प्रस्तौमि। कार्यक्रमस्य संयोजकः आचार्यः प्रशांत कुमार महला इति पश्चिमबङ्गस्य, एवमेव संकल्पस्य अस्य प्रकल्पस्य समन्वयकः अग्रजः डॉक्टर बुद्धेश्वर षडङ्गिवर्याः ये अध्यक्षाः सन्ति। श्री राधा माधव आदर्श संस्कृत महाविद्यालयस्य मणिपुरस्थस्य समेषाम् आचार्यवर्याणां पादपद्मयोः वन्दनं विदधामि। मम सौभाग्यमस्ति यत् अस्यां सभायां महन्तः विद्वांसः अत्र समुपस्थिताः सन्ति। एतेषां चरणारविन्देषु मया सर्वम् अध्ययनं श्रीचरणारविन्देषु एव लाल बहादुर शास्त्री राष्ट्रीय संस्कृत विश्वविद्यालये कृतम्। एते आचार्याः सन्ति ये अत्र समुपस्थिताः सन्ति। महतः प्रमोदस्य अयं विषयः। एते मम गुरवः मां पाठितवन्तः। एतेषां मम दीक्षागुरवः शिक्षागुरवश्च पूज्याः प्रोफेसर जयकांत शर्मा महोदयाः सन्ति। एतेषां श्रीचरणारविन्देषु एते महान्तः वैयाकरणाः विशिष्टाद्वैत वेदान्तिनः श्रीमद् रामानंद दर्शनस्य महान्तः आचार्याः सन्ति। रामानन्दाचार्य विरचितस्य वैष्णव मताब्ज भास्करस्य इत्यस्मिन् ग्रन्थे एतेषां टीकापि लाल बहादुर शास्त्री राष्ट्रीय संस्कृत विद्यापीठात् इदानीं विश्वविद्यालयः ततः प्रकाशिता वर्तते। एतेषां मम आचार्यवर्याणां श्रीचरणारविन्देषु प्रणामान् वितीर्य एतेषां कृपया सर्वेषाम् अपि कार्यजातं मम सुतरामेव सिद्ध्यति। आचार्याणां दर्शनं न इदानीं न भवति पटले। यदि एते दर्शनं प्रयच्छन्ति तर्हि अस्माकं समेषां सौभाग्यं स्यात्। एते वैयाकरणकेसिनः पदवाक्यप्रमाणज्ञाः पूज्याः आचार्य श्री जयकांत शर्मा महोदयाः एतेषां चरणारविन्देषु अहं प्रणमामि, साष्टाङ्गं प्रणमामि। अन्येपि यदा सूच्यां पश्यामि तत्र विदुष्याः राजस्थान संस्कृत अकादम्याः पूर्व अध्यक्षचराः पूज्याः डॉक्टर सुषमा सिंघवी महोदयाः अत्र सन्ति। राजस्थान विश्वविद्यालयस्य दर्शन विभागतः सेवानिवृत्ताः आचार्याः प्रोफेसर राजेंद्र प्रसाद शर्माणः अत्र सन्ति। भारतीय संचार संस्थानस्य IIMC इत्यस्य प्रोफेसर राकेश गोस्वामी महोदयाः सन्ति। जगद्गुरु रामानन्दाचार्य राजस्थान संस्कृत विश्वविद्यालये व्याकरण विभागे इयम् अध्यापिका वर्तते डॉक्टर खुशबू कुमारी। इयमपि वर्तते। अन्यान् अपि अहं पश्यामि। समेषां चरणारविन्देषु प्रणम्य अहं किञ्चित् रामानन्द दर्शन विषये अहं वदामि। भवन्तः सर्वे जानन्त्येव यत् तत्र आस्तिक नास्तिक भेदेन
भारतीयं दर्शनं द्विविधं वयं सर्वे जानीमः, भवन्तः सर्वे जानन्त्येव। तत्र मनोर्वाक्यमेव इत्यत्र प्रमाणं यत् नास्तिको वेदनिन्दकः, ये वेदनिन्दकाः सन्ति, वेदान् नोरवीकुर्वन्ति प्रमाणरूपेण, ये शब्दप्रमाणं न स्वीकुर्वन्ति, शब्दप्रमाणं यदि स्वीकुर्वन्ति तदापि वेदान् पुराणानि श्रीमद् रामायणं श्रीमद् महाभारतं च ये न स्वीकुर्वन्ति, ब्रह्मसूत्राणि च न स्वीकुर्वन्ति, ते तानि दर्शनानि नास्तिकदर्शनानि सन्ति। तेषु वयं सर्वे जानीमः चार्वाकाः, जैनबौद्धादीनि दर्शनानि सन्ति। परं यानि आस्तिकदर्शनान्यपि सन्ति, सांख्यदर्शनं, योगदर्शनं, वैशेषिकं दर्शनं, न्यायदर्शनं, मीमांसादर्शनम्, अन्ते च सर्वदर्शनं मूर्धन्यं वेदान्तदर्शनं वर्तते। तस्मिन् वेदान्तदर्शने तत्र भगवता बादरायणेन यानि ब्रह्मसूत्राणि रचयामास, भगवान् बादरायणः ब्रह्मसूत्राणि रचयामास, तत्र ब्रह्मसूत्रोपरि नैके आचार्याः स्वसिद्धान्तानुसारं भाष्यं रचितवन्तः इति वयं सर्वे जानीमः। तेषां भगवत् स्वरूपिणां सर्वेषाम् आचार्याणां परम्परा वर्तते। भगवत्पाद शङ्कराचार्याः, भगवत्पाद शेषावताराः, श्रीमद् रामानुजाचार्याः, एवमेव श्रीमद् मध्वाचार्याः, द्वैताद्वैतसिद्धान्तप्रवर्तकाः पूज्याः श्री भगवन् निम्बार्काचार्याः, शुद्धाद्वैतिनः आचार्याः, महाप्रभवः श्री वल्लभाचार्य महाराजाः, अस्यामेव आचार्य परम्परायां ये अन्यतमाः आचार्याः सन्ति, ते आचार्याः सन्ति जगद्गुरु श्रीमद् रामानन्दाचार्य महाराजाः। तत्र यदा बुद्धेश्वर षडङ्गी महोदयैः साकं वार्ता जाता, अहं प्रबोधितोऽहं सोमनाथ संस्कृत विश्वविद्यालये आचार्याः सन्ति दर्शन विभागे जानकी रमण महोदयाः, ते माम् तेषाम् आदेशः आसीत् यत् षडङ्गी महोदयैः साकं भवद्भिः तत्र एकं कार्यक्रमः करणीयः, तर्हि कः विषयः भवेत् इति चर्चायाम् अहं सर्वेषां कृते सूचयामि यत् परश्वः 21 जनवरी को परश्वः मंगलवासरे जगद्गुरु रामानन्दाचार्याणां जयन्त्युत्सवः वर्तते। आचार्याणां तत्र जयन्ती महोत्सवः वर्तते। 27 शताब्दी महोत्सवः आचार्याणां वर्तते। तेषां 13 शताब्द्यां तेषां जनिरभूत प्रयागे। इदानीं यत्र कुम्भपर्व महापर्व इति प्रचलति तत्रैव तेषां जनिरभूत्, तेषां प्राकट्यमभूत् प्रयागे। परं तेषां यत् मुख्य तत्र आचार्यस्थलमासीत्, यत् स्थलं तेन स्वगुरुणा भगवता श्री राघवानन्दाचार्येण प्राप्तं, तत्तु काश्यां पञ्चगङ्गाघट्टे अस्ति। तस्य नाम वर्तते श्रीमठ। श्रीमठ वस्तुतः जगद्गुरु रामानन्दाचार्यस्य ये तेषां सम्प्रदायस्य अनुयायिनः साधवः सन्ति, वैराग्यशीलाः महात्मानः सन्ति, तेषां समेषां योऽयं मुख्याचार्यस्थलम्, इदं मुख्याचार्यस्थलं वर्तते, तदाचार्यस्थलमस्ति काश्यां श्रीमठ। इदानीं तत्र विराजमानाः सन्ति महान्तः नैयायिकाः, पूज्याः वैराग्यमूर्तयः, तपोधनाः, महान्तः आचार्याः, पूज्याः जगद्गुरु स्वामी श्री रामनरेशाचार्य महाराजाः। इदानीं ते आचार्याः अपि अस्माकं स्मृतिपटले समायान्ति, ये इदानीं प्रयागराजे विराजमानाः सन्ति। तेषां चरणेष्वपि वयं सर्वे प्रणामान् वितीर्य, अहं श्रीमद् रामानन्दाचार्यस्य कीदृशी परम्परा आसीत् तत्र अहं किञ्चित् वदामि। परं राकेश गोस्वामिना यदुक्तमासीत् तत्र हिन्द्यामपि वक्तव्यं। तत्र इयं परम्परा वर्तते यत् अस्माकम् आचार्य परम्परायाम् एते ईदृशाः आचार्याः आसन् ये संस्कृत भाषायामपि येषां तत्र शास्त्राणि लिखितानि शास्त्राणि सन्ति, एवमेव हिन्द्यामपि सन्ति। अयं महान् सन्तोषः। तत्र आचार्य हजारीप्रसाद द्विवेदिनोक्तमासीत्, ये हिन्द्याः महान्तः विद्वांसः आसन्, मन्ये बंगप्रान्ते एव विश्वभारती विश्वविद्यालये आसन्, यत् आरती कीजे हनुमान ललाकी दुष्ट दलन रघुनाथ कलाकी इति हनुमतः
श्रीरामदूतस्य श्री हनुमतः या आरार्तिक्यं नीराजनं स्तुतिर्या वर्तते तद् स्तुतिः भगवता रामानन्दाचार्येणैव विलिखिता आसीत् इति रामचन्द्रशुक्लस्य हजारीप्रसाद द्विवेदिनः अन्येषामपि हिन्दी विदुषां निर्णयः वर्तते। अतः आरती लेखनस्य परंपरा तत्र जय जगदीश रे जय शिव ओंकार इत्यादि यः इयं परंपरा भगवता रामानन्दाचार्येणैव तत्र प्रारब्धा इति अस्माकं कृते गौरवभूता वर्तते। एवमेव गुरु नानक देवस्य या सिख परंपरा वर्तते तेषां यत् योऽयं पवित्रतमः ग्रन्थः वर्तते गुरु ग्रन्थ साहिबः तत्र गुरुद्वारेषु तस्यैव ग्रन्थस्य पाठादिकं भवति ते अर्चन्ति तमेव ग्रन्थं तस्मिन्नपि ग्रन्थे आचार्यपादैः विरचितानि हिन्द्यां विरचितानि पद्यानि सन्ति इति रामानन्दाचार्यस्य कीदृशं महत्त्वं वर्तते अस्माकं परम्परायां यत् ये संस्कृतज्ञाः सन्ति ते आचार्यरूपेण रामानन्दाचार्यं स्मरन्ति। एवमेव हिंदी भाषायाः देशज भाषायाः ये विद्वांसः सन्ति तेऽपि रामानन्दाचार्यं यत् रामानन्दाचार्यः अस्माकम् आसीत् संस्कृतज्ञाः कथयन्ति रामानन्दाचार्यः अस्माकम् आसीत् इति एतादृशी परम्परा एतेषाम् एव परम्परायाम् अभूत् श्रीमद् रामचरितमानस रचयितारः गोस्वामिनः तुलसीदास महाराजाः येषां रामचरितमानस ग्रन्थः देशज भाषायां तत्र अनुपमः ते कीदृशः ग्रन्थः अस्ति वयं सर्वे जानीमः। परं रामानन्द दर्शन विषये यदा किञ्चित् वयं यदि चर्चां कुर्मः तदा सर्वप्रथम अस्माकं मनसि पटले यस्य ग्रन्थस्य नाम आयाति तद् ग्रन्थः वर्तते वैष्णवमताब्ज भास्करः। भगवत्पाद रामानन्दाचार्येण ये ग्रन्थाः विलिखिताः सन्ति तेषां नामानि अहं वदामि। तेषु ग्रन्थेषु अन्यतमः ग्रन्थः वर्तते ब्रह्मसूत्रोपरि तेषाम् आनन्दभाष्यम्। आनन्दभाष्यं तत्र विशिष्टाद्वैतपरकमेव अस्ति परं श्रीभाष्यं यद् भगवत्पाद रामानुजाचार्येण विरचितं विशिष्टाद्वैत भाष्यमस्ति तद् भाष्यात् अयं भाष्यम् इदं भाष्यं तत्र किञ्चित् वैशिष्ट्यं भजते इति अहं किञ्चित् चर्चां अत्र हरे कृष्ण शतपथि गुरवः आचार्याः समुपस्थिताः सन्ति एवं गुरवः अपि समुपस्थिताः सन्ति। किञ्चित् तत्र एवं रामार्चा पद्धतिः इति ग्रन्थः वर्तते यस्यां हि भगवतः श्री सीतासमन्वितस्य श्री सत्यकामस्य सत्यसङ्कल्पस्य भगवतः श्री रामचन्द्रस्य अर्चा विषये तत्त्वं प्रतिपादितं भगवता रामानन्दाचार्येण। एवमेव गीतानन्द भाष्यं वर्तते गीतायाम् उपनिषत्सु अपि आचार्याणाम् आनन्द भाष्याणि सन्ति परं समेषां भाष्याणां यस्मिन् ग्रन्थे तत्र रामानन्द विशिष्टाद्वैतं रामानुज विशिष्टाद्वैतात् कथं वर्तते इति जिज्ञासायां तत्र सर्वेषां समाहार रूपेण वैष्णवमताब्ज भास्करः योऽयं ग्रन्थः भगवता रामानन्दाचार्येण प्रकल्पितः तस्मिन् ग्रन्थे रामानन्द दर्शनस्य समग्रमपि वर्णनं भगवत्पादैः स्वशिष्याय स रामानन्दाचार्यः स्वशिष्याय श्रीमत् सुरसुरानन्दाचार्यः इत्यस्मै उपदिदेश। तत्र आचार्याणां 12 शिष्याः आसन् तेषां बहवः शिष्याः आसन् परं तेषु सर्वेष्वेव शिष्येषु 12 शिष्याः प्रमुखाः आसन्। एतेषु 12 शिष्येषु के शिष्याः आसन् एतेषां नामानि इतिहासरूपेण अस्माभिः भक्तमाल इत्यस्मिन् ग्रन्थे प्राप्यते। इदं ग्रन्थ 16 शताब्द्यायाः प्रारम्भे राजस्थानस्य सीकर इति नाम्नि नगरस्य इति नामकस्य नगरस्य रैवासा इति नामके ग्रामे यत्र हि रामानन्द सम्प्रदायस्य मन्दिरं वर्तते भगवता रघुनाथस्य तस्मिन् मन्दिरे श्री नारायणदासेन नाभादास इत्यपरनामधेयेन महात्मना भक्तमाल ग्रन्थाः विरचिताः। तत्र आयाति तेषां शिष्याणां नामानि अनन्तानन्द कबीर सुखा सुरसुरा पद्मावती नरहरि पीपा भावानंद रैदास धनासेन सुरसरी की घर हरि औरों शिष्य प्रशिष्य एकते एक उजागर विश्व मंगलाधार भक्ति श्रद्धा के आगर बहुत काल बपुधारी के प्रणत जनन को पार किय रामानंद रघुनाथ जो द्वितीय सेतु जग तरण किए। रामानंद रघुनाथ ज्यो किंचित हिंद्यां वदामि
भगवान श्री रामचंद्र जी के समान ही भगवान रामानंदाचार्य ने एक ऐसे भक्ति सेतु का निर्माण किया जिस भक्ति सेतु से बिना किसी जाति भेद के, बिना किसी वर्ण भेद के, लिंग भेद के, वर्ग भेद के अनेक भक्तों ने भगवान को प्राप्त कर लिया। अगस्त्य संगीतायाम प्राप्यते यत माघ कृष्णस्य सप्तम्यां राम भक्ति प्रवर्तकः रामानन्दः स्वयं रामः प्रादुर्भूतो महीतले इति अस्माकम् आचार्याणां परंपरायां श्रूयते यत् रामानन्दः स्वयं राम एव रामानन्दाचार्य रूपेण अवतीर्य भक्तानां कल्याणाय तत् सेतु रचयामास। तत् सेतु तत् प्रस्तरैः निर्मितः सेतु नासीत्, तत्तु भक्ति सेतुरासीत् यत् भक्त्या एव भक्त्या लभ्यस्त्वनन्यया। गीतायां भगवता श्रीकृष्णेन यत् कथितमासीत् यत् भक्त्या हे अर्जुन अहं भक्त्या एव लभ्यः, अहं भक्त्या एव प्राप्यः। तर्हि सुरसुरानन्दाचार्यः वैष्णव मताब्ज भास्करे स्वगुरुं भगवन्तम् आचार्यपादं श्री रामानन्दं पृच्छति। तत् प्रश्नः आसीत् वैष्णव मताब्ज भास्करे अयं चतुर्थः यत् तत्त्वं किं किञ्च जाप्यं परमीय विबुधैः वैष्णवैः ध्यानमिष्टम्। अत्र प्रश्नाः सन्ति। मुक्तेः किं साधनं, मुक्तेः किं साधनं सद्वर अधिकतमो धर्म एकोस्ति कश्च धर्माणां वैष्णवास्ते गुरुवर कतिधा लक्षणं किंच तेषां कालक्षेपः किमाप्यं कथमुरुशुभदं कुत्र कार्यो निवासः। अस्य अर्थः वर्तते हे गुरुवर, हे आचार्य, हे आचार्यवर, हे भगवान रामानंद, अस्मिन् संसारे तत्त्वं किमस्ति? अयं प्रथमः प्रश्नः। विबुधैः विज्ञैः वैष्णवैः श्रीराम पदाश्रितैः श्रीरामचरणारविन्देषु शरणागतैः भक्तैः वैष्णवैः परं जाप्यं किम् अस्ति? तेन तैः किं जाप्यमस्ति? वैष्णवैः इष्टं ध्यानं किमस्ति? मुक्तेः मोक्षस्य सर्वश्रेष्ठ साधनं किमस्ति? अग्रे वर्तते श्लोके धर्माणां मध्ये अधिकतमः अतिशय श्रेष्ठः एकः अर्थात मुख्यः धर्मश्च कोस्ति। धर्मेषु मुख्यः धर्मः कोस्ति? हे सदवर, हे आचार्य इति सुरसुराः पृच्छति भगवन्तं रामानन्दाचार्यं। ते वैष्णवाः कतिधाः, वैष्णवानां भेदाः, ते वैष्णवाः कतिधाः, कति प्रकाराः सन्ति? तेषां यदि ते वैष्णवानां लक्षणं किमस्ति? ते वैष्णवाः कीदृशाः सन्ति? तेषां लक्षणं किमस्ति? तैः वैष्णवैः, ये वैष्णवाः सन्ति श्रीरामपदारविन्दाश्रिताः, ते वैष्णवाः तैः वैष्णवैः कुत्र? भारतस्य सम्पूर्णमपि भारतं तत्र तीर्थस्वरूपमेव वर्तते, परं भारतेष्वपि, भारतस्य विभिन्नेष्वपि नगरेष्वपि ग्रामेष्वपि सत्स्वपि तैः वैष्णवैः कस्मिन् देशे निवासाः कार्याः? तत्र कालक्षेपः, वैष्णवैः कालक्षेपः कथं केन प्रकारेण कार्याः? सुरसुरानन्दाचार्य प्रश्नोत्तरभूत साधन समूहान्वितैः वैष्णवैः रामानंद संप्रदाय अनुयायिभिः वैष्णवैः सद्भिः मोक्षप्रदम् आप्यं प्राप्यं किं भविष्यति इति अयं प्रश्नः वर्तते। मन्ये तत्र रामानंद दर्शनस्य अपूर्वतायाः विषये अयं प्रथमः प्रश्नः भगवता श्री सुरसुरानन्दाचार्येण पृष्टः आसीत्। तत्र समाधानं भगवत्पाद रामानन्दाचार्यैः वैष्णवमताब्ज भास्करे विस्तरेण कृतम्। अहं सर्वान् प्रार्थयामि यत् अस्यैव वैष्णवमताब्ज भास्करस्य टीका समन्वितस्य प्रकाशनं
श्री लाल बहादुर शास्त्री राष्ट्रीय संस्कृत विश्वविद्यालयतः अभूत्। मन्ये किञ्चित् वर्षपूर्वमेव अस्माकं गुरवः ये रामानंद वेदान्तस्य महन्तः विद्वांसः सन्ति, सर्वेपि रामानन्दीयाः तान् गुरून् जानन्ति। ते आचार्य जयकांत शर्मा महोदयैः विशिष्टाद्वैत वेदान्तस्य वैष्णवताब्ज भास्करस्य संस्कृत टीका, हिंदी टीका च तत्र वर्तते। मैं केवल राकेश गोस्वामी जी को सुन रहे हैं इसलिए मैं इसको बता रहा हूं कि वैष्णवों के लक्षणों को लेकर के भगवत पाद रामानंदाचार्य जी ने जितनी बातों को कहा और उन्होंने कि पूछा कि वैष्णव कैसे होते हैं, क्या होते हैं, उनका क्या करना चाहिए, कैसे है, क्या है, इन सारी बातों को जब उन्होंने अपने गुरु से पूछा, रामानंदाचार्य जी महाराज से जब वैष्णव मताब्ज ग्रंथ में पूछा, तो उन्होंने भगवान रामानुजाचार्य के समान ही रामानंदाचार्य जी महाराज ने जो बात बताई, तो ये प्रमेय पदार्थाः सन्ति तत्वं जप ध्यान साधन धर्म वैष्णव भेद लक्षण कालक्षेपः प्राप्य निवास योग्य देश, इस प्रकार से ये 10 प्रमेय पदार्थ हैं। अब इसमें उन्होंने जो रामानंदाचार्य जी महाराज ने जो बात को कही है वह बात इतनी महत्वपूर्ण है। वह एक श्लोक है बहुत सुंदर, उस श्लोक में आप लोगों को श्रवण करवा देता हूं। उस श्लोक में रामानंदाचार्य जी महाराज ने जो एक एक चीज का निराकरण किया, प्रश्नानाम एकमाद्यम त्रिकमपि शृणु तद भेदतो नाम भेदैः नित्यः नित्याज्ञा चेतनासा प्रकृतिर विकृतिः विश्वयोनिः शुभैका नाना वर्णात्मिका त्रिगुण सुनिलया व्यक्त शब्दाभिधेया निर्व्यापारा परार्था महद अहमिति सु उच्यते तत्त्वविद्भिः। भगवत्पाद रामानंदाचार्येण तत्र कथितमासीत् यत् तत्त्वविद्भिः तद्वेदताः त्रिकं तत्र विशिष्टाद्वैत वेदान्ते भगवत्पाद रामानुजाचार्येण यानि त्रीणि तत्त्वानि स्वीकृतानि तत्र चिद अचिद ब्रह्म च, तत्र चिद जीवः अचित प्रकृतिः ब्रह्म श्रीमन्नारायणः परमपुरुषोत्तमः। तत्र श्रीभाष्ये एव अखिल भुवन जन्म स्थेम भंगादिलीले विनत विविध भूत भ्रातरक्षैक दीक्षे श्रुति शिरसि विदीप्ते ब्रह्मणि श्रीनिवासे भवतु मम परस्मिन् श्रीमुषी भक्ति रूपा। तत्र ब्रह्म शब्दस्य कोऽर्थः इत्यत्र श्रीभाष्ये भगवता रामानुजाचार्येण लिखितमस्ति श्रीभाष्ये। अथातो ब्रह्म जिज्ञासा इत्यत्र ब्रह्म शब्दार्थ परम पुरुषोत्तमः। कथं परम पुरुषोत्तमः आयाति, भगवतः बहूनि नामानि सन्ति, अतः भगवान स्वयमेव कथयति श्रीमद्भगवद्गीतायां यस्माक्षरमतीतोऽहम् अक्षरादपि चोत्तमः अतोऽस्मि लोके वेदे च प्रथितः पुरुषोत्तमः। स्वस्य महिमानं स्वयमेव प्रकटयति परमात्मा यत् अहं पुरुषोत्तमः। अतः अथातो ब्रह्म जिज्ञासा इत्यत्र ब्रह्म शब्दवाच्याः परम पुरुषोत्तमः। एवमेव भगवत रामानंद संप्रदायस्य इदं वैशिष्ट्यम् अस्ति यत् अत्र तत् ब्रह्म पदवाच्यः परमात्मा भगवान श्री रामचंद्रः यो हि समस्त चिदचिद विशिष्टः परम अद्वैतं तत्वं वर्तते स एव तदेव ब्रह्म भगवान श्री रामचंद्र महाराज। एकम तत्वम अर्थात एक ही ब्रह्म तत्व प्रमेय तत्व है। इसी को 3 रूपों में वर्णित किया गया है, चित जीव अचित प्रकृति, इनसे प्राप्त होती है मंत्र और परमात्मा में अभेद संबंध भी शास्त्र सिद्ध है। क्योंकि रामानंदाचार्य जी वैष्णव मताब्ज भास्कर में लिखते हैं प्राप्यश्च प्रापकोपि और एते आचार्याः सन्ति रघुवीर शरण महाराजाः ते अर्थ प्रकाशिकायां लिखन्ति तादृश राम स्वरूप प्रतिपादिकत्वान् मंत्रोपि तस्य तादृकेवेति भावः। अतः जप्य मंत्र का प्रमेयत्व वहां स्वतः सिद्ध होता है। इसी प्रकार से तृतीय प्रमेय जो ध्यान है, अर्थात ध्यान श्री भाष्ये आयाति तत्र तैलधारावद विच्छिन्न स्मृति संतान रूपमत्र आयाति तत्र प्रत्ययैक तानता ध्यानम्। एवमेव तत्र सामंजस्यं परम साधनम यत् शब्द आयाति किम साधनम, तत्र साधन रूपेण 5 संस्कार संपन्न तापः पुण्ड्रः तथा नाम मंत्रो माला च पंचमः। परम रामानंद संप्रदायं वैशिष्ट्यमस्ति ये शंख चक्रांकित बाहुदंडाः। रामानंद संप्रदाये शंख चक्रांकनं न भवति, तत्र धनुर्बाणांकनं भवति बाहुदंडयोः। तत्र आचार्याः बाहुदंडयोः तप्त धनुर्बाणयोः अंकनं कुर्वन्ति। एवमेव वयं सर्वे परमात्मनः विशिष्टाद्वैत वेदान्ते तत्र जीवस्य यत् स्वरूपम् अस्ति तत्र
यामुनाचार्येण भगवत्पाद यामुनाचार्येण यल् लक्षणं दीयते तस्मिन् ग्रन्थे सिद्धित्रयम् इत्यस्मिन् ग्रन्थे देहेन्द्रिय मन प्राण धीभ्योन्यो साधन नित्यो व्यापी प्रतिक्षेत्रम् आत्मा भिन्न स्वतः सुखी तत्र जीवस्त्रिविध बद्धमुक्त नित्य भेदात् श्रीमद् रामानंद संप्रदाये तत्र यदि जीवस्य चर्चा क्रियते तर्हि भगवतः भक्त द्विविधं जीव द्विविधं बद्ध मुक्त बद्ध वैष्णवोपि तत्र द्विविधं बुभुक्षु मुमुक्षु भेदात् ये सांसारिक भोगान् इच्छन्ति ते तत्र बुभुक्षु मोक्षकामी तु एवमेव तत्र सामञ्जस्यं वर्तते यत् पुत्रकार्यो निवासः परब्रह्म स्वरूप श्री सीताराम परब्रह्म स्वरूपः श्रीरामः एव प्राप्यः पदार्थः तत्र अंतिमः वर्तते भगवतः यानि स्थानानि सन्ति तीर्थानि सन्ति श्री अयोध्या श्री काशी मथुरा इत्यादि तत्रैव तीर्थेषु भक्तैः निवासः करणीयः है। रामानुज दर्शन में द्रव्याद्रव्य प्रभेदात् द्रव्य और अद्रव्य से भेद द्रव्य अद्रव्य भेदात् तत्र प्रमेयं द्विविधम् अत्र प्रमेयं दशविध प्रमेय पदार्थाः सन्ति। रामानंद दर्शन दीपककार मतानुसारं रामानंद दर्शने प्रमाणान्यपि षडेव प्रत्यक्षमनुमानं शब्द उपमानम् अर्थापत्तिः अभावश्च मही तत्र रामानुज दर्शने प्रमाणानि त्रीण्येव तर्हि कथं षड् प्रमाणानि सन्ति तत्र वाल्मीकि रामायणे आयाति तत्र उदाहरणमपि दत्तम् अस्ति रामानंद दर्शने राम षड्युक्तयो लोके याभिः सर्वोऽनुदृश्यते राम षड्युक्तयो लोके याभिः सर्वोऽनुदृश्यते एवमेव रामानंद दर्शने तत्र उपासना दीक्षा मंत्र ब्रह्मणः अन्यतपि एका चर्चा वर्तते यत् तत्र भगवत्पाद रामानन्दाचार्याणां ये शिष्याः सन्ति तेषां शिष्याणामपि भिन्ना कथा वर्तते। केचित् शिष्याः सगुण ब्रह्मणः समुपासकाः सन्ति अनन्तानन्दाचार्याः भावानन्दाचार्याः केचन शिष्याः निर्गुण ब्रह्मणः समुपासकाः आसन् यथा कबीर रविदास धन्ना जाट सेना इत्यादयः ये भक्ता साक्षात् जगद्गुरोः रामानन्दाचार्यस्य शिष्याः बभूवुः ते निर्गुणोपासका अद्यावधि तेषां परंपराः प्रचलन्ति दादु परंपरा रामस्नेही परंपरा कबीर पंथ परंपरा रविदास परंपरा तत्र रामानंद संप्रदाय वस्तुतः ब्रह्मणः सगुणत्वमेव भगवत्पाद रामानन्दाचार्येण अंगीकृतम् अस्ति परं तत्र धर्म संरक्षणार्थं सनातन धर्मस्य संरक्षणार्थं तत्र भगवत्पाद रामानन्दाचार्येण ब्रह्मणः सगुणत्वं निर्गुणत्वम् इति धाराद्वयं स्वीकृतम् इति मया श्रुतमासीत् अस्माकं गुरुचरणारविन्देषु परम एका चर्चा इदानीं मया क्रियते यत् बहवः जनाः इत्थं वदन्ति ये इतिहासज्ञाः सन्ति अथवा ये तत्र दर्शनशास्त्रस्य इतिहासोपरि कार्यं कुर्वन्ति यत् तत्र रामानुज संप्रदायस्येव एका शाखा वर्तते तर्हि इत्यस्मिन् विषये ऊनविंशत्युत्तर वत्सरे वाराणसीतः एकायाः स्मारिकायाः प्रकाशनम् अभूत् श्रीमठतः तस्यां स्मारिकायां रामानंद संप्रदायस्य प्रमुखाचार्यः प्रधानाचार्यः श्रीमद् रामनरेशाचार्यः इत्थं लिखति अहं श्रावयामि भवद्भ्यः तत् श्रीमद् रामनरेशाचार्याणाम् इमानि वाक्यानि सन्ति ते लिखन्ति कुछ समानताओं को देखकर विद्वानों ने रामानुज संप्रदाय के अंतर्गत ही रामानंद संप्रदाय को स्वीकार किया है। आंशिक समानताओं के आधार पर तो सभी संप्रदायों को एक रूप में ही स्वीकार किया जा सकता है, अलग अलग मानने की कोई आवश्यकता ही नहीं है। इसी आंशिक साम्य के कारण किसी ने भगवान आद्य शंकराचार्य को भी प्रच्छन्न बौद्ध कहा था। उन्हें शंकराचार्य भी बौद्ध के रूप में दिखाई दिए जिन्होंने बौद्धों के अवैदिक महल को भारत भूमि से उखाड़ने में अनुपम भूमिका निभाई। न्याय दर्शन के द्वितीय सूत्र दुख जन्म प्रवृत्ति दोष मिथ्या ज्ञानानाम उत्तरोत्तरापाये तदंतरापायाद अपवर्गः के भाष्य की व्याख्या करते हुए
वार्तिककार उद्योतकर ने संप्रदाय शब्द की व्याख्या करते हुए लिखा है, शिष्याचार्य संबंधस्य अविच्छेदेन शास्त्रावाप्तिर नाम संप्रदायः। इसका भाव है कि शास्त्र की वह प्राप्ति जो शिष्य एवं आचार्य के अविच्छिन्न संबंध के द्वारा हो उसे ही संप्रदाय कहते हैं। स्वामी राघवानंदाचार्य ने अपने शिष्य स्वामी रामानंद जी महाराज को राम मंत्र का उपदेश किया था तथा उन्हें श्री रामोपासना में प्रवृत्त किया था, जिसके आधार पर यह सुनिश्चित होता है कि उन्हें भी अर्थात स्वामी राघवानंदाचार्य को भी अपनी अविच्छिन्न गुरु परंपरा से षडक्षर श्री राम मंत्र की तथा श्री रामोपासना की ही प्राप्ति हुई होगी। गुरु परंपरा से अप्राप्त मंत्र का उपदेश वैदिक सनातन धर्मोद्यान के परम संरक्षक स्वामी राघवानंदाचार्य जी महाराज अपने शिष्य स्वामी राघवानंदाचार्य कभी नहीं कर सकते थे, जबकि यह स्पष्ट है कि रामानुज संप्रदाय में कभी भी मुख्य रूप से राम मंत्र का उपदेश नहीं होता है। वहां अष्टाक्षर ओम नमो नारायणाय इस मंत्र का ही उपदेश होता है। अतएव स्वामी राघवानंद को या तो शास्त्र मर्यादा विमुख स्वच्छंदचारी स्वीकार करना पड़ेगा या किसी ऐसी अनादि वैदिक परंपरा से जोड़ना पड़ेगा जिसमें राम मंत्र एवं रामोपासना का अनादि अविच्छिन्न प्रवाह हो। सभी संप्रदायाचार्यों ने अपने परमोपास्यों को ही अपने संप्रदाय का मूल तथा परमाचार्य माना है। जैसे रामानुज संप्रदाय में लक्ष्मीनाथ समारंभाम नाथयामुन मध्यमाम अस्मदाचार्य पर्यंताम वंदे गुरु परंपराम, वे भगवान लक्ष्मीनाथ को अपने संप्रदाय का मूल तथा परमाचार्य मानते हैं। इसी क्रम में रामानंद संप्रदाय के मूल एवं परमाचार्य किसी भी प्रकार से भगवान लक्ष्मीनाथ नहीं हो सकते। अतः पूर्व लेखकों का लेखन ही जिनके लेखन का मूल आधार है, ऐसे वैदिक मर्यादाओं के शून्य स्वतंत्र चिंतन शक्ति से रहित भारतीय परंपराओं के शत्रु एवं पाश्चात्य विचारों को ही परम वेद के रूप में स्वीकार करने वाले लोगों ने आंखों पर पट्टी बांधकर रामानंद संप्रदाय को रामानुज संप्रदाय के अंतर्गत स्वीकार किया है। इति भगवत्पाद राम नरेशाचार्येण विलिखितमासीत्। अनेन स्पष्टं भवति यत् रामानंद संप्रदायः भिन्नः संप्रदायः वैदिकः संप्रदायः अनादि संप्रदायः यस्मिन् हि संप्रदाये राम मंत्रस्य अनादि अविच्छिन्ना परंपरा वर्तते। षडक्षर राम मंत्र राजस्य तस्य तत्संप्रदायस्य दर्शनमपि भिन्नं, तत्संप्रदायस्य आचार्य परंपरा अपि भिन्ना, तत्संप्रदायस्य ये तत्र साधवः सन्ति तेषां वैष्णवाः सन्ति, तेषां समेषां साधूनां वैष्णवानां आचाराः अपि भिन्नाः, तेषां ज्ञेय ग्रन्थः श्रीमद् वाल्मीकि रामायणं वर्तते। ये लक्ष्मीनाथं स्वीकुर्वन्ति परमाचार्य रूपेण, तेपि वाल्मीकि रामायणं पठन्ति, ते कथं न अन्य विष्णुपुराणादिकं पठन्ति। परं रामानंद संप्रदाये यत्र परमाचार्याः भगवन्तः श्री रामचन्द्राः सन्ति, ते वाल्मीकि रामायणस्य ये ग्रन्थरूपेण तदेव पठन्ति वैष्णवाः साधवः इति अस्माकं समेषां सौभाग्यं वर्तते। मम प्रार्थना वर्तते यत् किञ्चित् मया यत् पठितमासीत् एवमेव किञ्चित् मया उक्तमासीत् तत् समेषां भवद्भिः सामान्यतः सहजैव संगृह्य अत्र आचार्याः सन्ति। मम गुरवः प्रोफेसर श्रीमद् जयकान्त शर्मा महोदयाः अहं प्रार्थये यत् ते यदि आशीर्वचांसि अस्मभ्यः प्रयच्छन्ति तर्हि मत्कृते अस्माकं समेषां कृते सौभाग्यं स्यात्। प्रणामः। यावत् स्थास्यन्ति गिरयः सरितस्य महितले तावत् रामायणी कथा लोकेषु प्रचरिष्यति। भवतः वक्तव्येन सम्यक् रूपेण प्रतिपादितं भवति। रामाय रामचन्द्राय रामभद्राय वेधसे रघुनाथाय नाथाय सीतया पतये नमः। मन्ये बहुविधम् आनन्देन परिपूर्णः श्रीरामः श्रीरामानन्द नामस्य यथार्थता प्रतिपाद्यते। भवतः दार्शनिक विषयः श्रीरामानन्द दर्शनस्य बहु हृदयस्पर्शी आसीत्। महोदयः
भवतः कृते अतीव धन्यवादम् अहं समर्पयामि। पुनश्च भवतः नवदर्शने विषये पूर्वं कथितं सर्वं वैष्णव संप्रदाये अंतर्गत श्रीरामचन्द्रस्य जीवनी आधारित भवति। रामः न केवलं भारतवर्षस्य समग्र विश्व विदितः वन्दनीयः, अतः भवतः दर्शनस्य अपूर्वता अतीव शोभनीयम्। अधुना अहम् अग्रजकल्प डॉक्टर बुद्धेश्वर षडङ्गी महोदयन् अनुरोधं करोमि, कापि यदि सूचना अस्ति आगामी सप्ताह विषये तर्हि कथयन्तु महोदयः। षडङ्गी महोदयाः प्रार्थ्यन्ते यत् अस्माकं गुरवः भवन्तः भवतां या इच्छा सा परिपूर्णा गुरवः सम्प्रार्थ्यन्ते इदानीं ते तु वाक्यद्वयेन आशीर्वचनं प्रयच्छन्ति। गुरुजी आप विराजन हैं, आदरणीय गुरुजी जयकांत जी, गुरुजी आप विराजन हैं। हाँ, जयकांत महोदय संप्रार्थ्यन्ते, कृपया आशीर्वचनं प्रयच्छन्तु। सीतानाथ समारंभां रामानंदारी मध्यमां स्मदाचारी पर्यन्तां वन्दे गुरु परंपरां। सर्वानपि सुधीजनान् यथायथं संभावयन् अद्यतन व्याख्यानम् अतिमात्रं प्रशंसन् समेषां श्रोतृवर्गाणां व्याख्यात्री वर्यस्य च समेषां समुदितं मंगलं भूयात्। अद्यतनं व्याख्यानम् अतिमात्रं निर्दुष्टं प्रेरणाप्रदं चासीत् इति भावयन् भगवन्तं सीतानाथं प्रणमन् वाञ्छामि विरन्तुं। नमस्कारः। अस्तु, धन्यवादाः आचार्य जयकान्त महोदयाः, अपि च भवतां शिष्यप्रवराः अस्माकं कुशलेन्द्र दास महोदयाः। दासशब्देन एव विनम्रता झटित्येव अवगच्छति, वयं जानीमः। एतदर्थं मया तु पूर्वमेव उक्तम्, अपूर्वं यद् वस्तु प्रथयति विना कारणकलां जगद्ग्रावप्रख्यं रसभरात् पारयति च प्रमात् प्रख्योपाख्यां प्रसरसुभगां भावयति च सरस्वत्याः तत्त्वं कविसहृदयाख्यं विजयते। अतएव कविनां कृते नवीनतया या नवीना दृष्टिर्भवति ततो अधिका दृष्टिः भवति भावयत्री प्रतिभावतां। तथैव अस्माकं कुशलेन्द्रदास महोदयाः तेषां भावयत्री प्रतिभया वयं तावत् सर्वे प्रीताः आनन्दिताश्च। अस्तु, रामानन्द दर्शनस्य अपूर्वता यद् विद्यते सा अपूर्वता अद्य सम्यक्तया एव आचार्यैः प्रत्यपादि। वयमपि कृतकृत्याः। भविष्यत्काले अपि यदा अस्माकं प्रार्थना भविष्यति तदा तु ते आगत्य पुनश्च अस्मिन् दर्शने दुरूहतत्त्वम् आविष्करिष्यन्ति इति अस्माकं तु विनम्रा प्रार्थना। आगामिनि भानुवासरे वयं तथैव दर्शनतत्त्वम् आधारीकृत्य व्याख्यानं श्रोष्यामः। इदानीं धन्यवादस्य कालः समागतः, अतः अस्माकम् उमाकान्तपण्डा महोदयाः सन्ति। सर्वान् एकतन्त्रेण धन्यवादं प्रदाय ते सद्विमन्त्रम् उपस्थापयन्तु। आचार्यः उमाकान्तपण्डा महोदयः, निर्देशकः महर्षि व्यासदेव राष्ट्रीय प्राच्य विद्या गवेषणा केन्द्रस्य। सर्वेभ्यो नमो नमः। I am very fortunate. I have listened the talk given by the resource person, and thanks to all. Thanks to Kushalendra Das. Thanks to all those who have attended the meeting. It is very imperative to all. Thank you. Om Swasti no Indra Bruddhasravaha Swasti na Pusa Vishwavedaha Swasti no Tarkyo Arishtanemi Swasti no Bruhaspati Dadhatu Om Bhadram Kannebhi Shrunayama Deva
भद्रं पश्येम क्षवीर्यजत्रः स्थिरैरङ्गैः सष्टुवान् सस्तनुभिः व्यसेमहि देवहितं जदायुः ओम जहो शांति अंतरिक्षम शांति पृथ्वी शांतिरापः शांति ओषधय शांति वनस्पतय शांति विश्वे देवा शांति ब्रह्म शांति सर्वं शांति शांतिरेव शांति सामा शांतिरेधि ओम शांति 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 ओम सर्वेभ्यो नमो नमः। सर्वे अनम्यूट कुर्वन्तु विश्व कल्याणार्थं प्रार्थनां करिष्यामः। सर्वे भवन्तु सुखिनः सर्वे सर्वेभ्यो नमो नमः। जयतु भारतम, जयतु संस्कृतम, जयतु अनुसंधानम, जयतु व्यासायनम, जयतु रामानंद दर्शनम। शोभनम शोभनम अति शोभनम उत्तम। बहुत अच्छा हुआ व्याख्यान। फिर भविष्य में हम देखेंगे, जानकी जी को बोल के फिर दूसरा व्याख्यान में हम लोग करवाएंगे। और इसके लिए आपका एक सर्टिफिकेट यहाँ से दिया जाएगा, व्याख्यान दिए बोल के, वो सर्टिफिकेट भी तुरंत आपको मिल जाएगा। ठीक है, धन्यवाद। फिर मिलते हैं हम लोग। मैं आपको नाम और वो लिख के भेज देता हूँ सर, है ना? हाँ भेज दीजिए, कोई दिक्कत। नमो नमः, पुनर्मिलामः।